Sarva Mangala Mangalyam Sarva Papa Pranashanam Chinta Shok Prashamanam Ayurvartha Namuttamam. सविता सूर्यः खगः पुषः गभस्तिमान् सुवर्णा सादृशो धनुः हिरण्यारेतदिवकरः. माधिपो विश्वभावनः तेजसामापि तेजस्वी द्वादशात्मा नमोऽस्तु ते. कृतघ्नाघ्नाय देवाय ज्योतिषं पतये नमः. Thank you.
नमपत्सु कर्चिषु कांतारेषु वयेषु च कीर्तियान् पुरुषः कश्चिन् नवसिदति राघवा। हृष्टात्मा युद्धया समुपागतम् सर्वयात्नेन महता वदे तस्य धृतो भवत्। अथ रविरावदन्निरीक्ष्य रामम् मुदितमनः परमं प्रहृष्टामनः निशिचरपते संशयं विदित्वा सुरगना मध्यागतो वचस्वरेति।